Rig Veda Samhita, the extended measure. The eighth mandala begins with elongated rhythmic cadences designed for sustained invocation. These chants deepen the rhythm, matching the continuous pouring of Soma for Indra. Indra is the one who grows vast through these libations, and the sequence of offering and response is direct. The repetition in these hymns is a method of building praise through accumulation, where each verse adds to the power of the last. This section establishes a sustained relationship between the giver and the divine receiver. The form of the chant itself mirrors the constant flow of the ritual. Rigveda ಸಂಹಿತಾ, ಪ್ರಗಾಥ ಛಂದಸ್ಸಿನ ತಾಳಬದ್ಧ ಹಾರಾಟ. ಈಗ ದೃಷ್ಟಿಯು ತಾಳದ ರೆಕ್ಕೆಗಳ ಮೇಲೆ ಹಾರಾಟವನ್ನು ತೆಗೆದುಕೊಳ್ಳುತ್ತದೆ. ಪ್ರಗಾಥದ ವೇಗವಾದ ಮತ್ತು ಸ್ಪಂದಿಸುವ ಛಂದಸ್ಸು. ಇವು ಕೇವಲ ಉಚ್ಚರಿಸಲ್ಪಡುವ ಶಬ್ದಗಳಲ್ಲ, ಬದಲಿಗೆ ಗಾಯನ ಮಾಡಲ್ಪಟ್ಟ, ನೃತ್ಯ ಮಾಡಲ್ಪಟ್ಟ ಮತ್ತು ರಕ್ತದ ನಾಡಿಯಲ್ಲಿ ಅನುಭವಿಸಲ್ಪಟ್ಟ ಮಂತ್ರಗಳು. ನಾವು ಧ್ವನಿಯು ಶಕ್ತಿಯಾಗುವ ಮತ್ತು ಸ್ತೋತ್ರವು ಹಾರಾಟವಾಗುವ ಪ್ರದೇಶವನ್ನು ಪ್ರವೇಶಿಸುತ್ತಿದ್ದೇವೆ. ಇಲ್ಲಿ ಸ್ತೋತ್ರಗಳು ಸಂಪೂರ್ಣವಾಗಿ ಇಂದ್ರದೇವನವರಿಗೆ ಸಮರ್ಪಿತವಾಗಿವೆ. ಇವರು ಕೇವಲ ಕಾಳಗದ ದೇವತೆಯಾಗಿಯಲ್ಲ, ಬದಲಿಗೆ ಚೈತನ್ಯದ ದೇವತೆಯಾಗಿ ಮತ್ತು ಉತ್ಸಾಹದ ಛಂದಸ್ಸಿನಲ್ಲಿ ಹಬ್ಬಿಸಲ್ಪಡುವ ಪ್ರಾಣಶಕ್ತಿಯ ಅಧಿಪತಿಯಾಗಿ ಇಲ್ಲಿ ಪ್ರಕಟವಾಗುತ್ತಾರೆ. ಪ್ರಗಾಥ ಛಂದಸ್ಸು ಸಾಮಾನ್ಯ ಪದ್ಯವಲ್ಲ, ಅದೊಂದು ತಾಳಬದ್ಧ ವಾಹನ, ಮನಸ್ಸನ್ನು ಜಾಗೃತಿಯ ಉನ್ನತ ಸ್ಥಿತಿಗಳಿಗೆ ಸಾಗಿಸಲು ವಿನ್ಯಾಸಗೊಳಿಸಲ್ಪಟ್ಟ ಧ್ವನಿಯ ರಥವಿದು. ಪ್ರತಿ ಅಕ್ಷರವು ಒಂದು ಹೊಡೆತ, ಪ್ರತಿ ಸಾಲು ಒಂದು ತರಂಗ ಮತ್ತು ಪ್ರತಿ ಮಂತ್ರವು ಒಂದು ಆರೋಹಣವಾಗಿದೆ. ಈ ಸ್ತೋತ್ರಗಳಲ್ಲಿ ಇಂದ್ರದೇವನವರು ಅಪಾರ ಶಕ್ತಿಯಾಗಿದ್ದಾರೆ. ಭೇದನದ ಉಲ್ಲಾಸ, ಸ್ಪಷ್ಟತೆಯ ಸಂತೋಷ ಮತ್ತು ದೀರ್ಘರಾತ್ರಿಯ ನಂತರ ಬರುವ ಬೆಳಗಿನ ಚೈತನ್ಯ ಇವರದು. ಇವರನ್ನು ಗಾಂಭೀರ್ಯದಿಂದ ಮಾತ್ರವಲ್ಲ, ಚೇತನದಿಂದ ಮತ್ತು ಆನಂದೋಲ್ಲಾಸದಿಂದ ಆವಾಹಿಸಲಾಗುತ್ತದೆ. ಮಂತ್ರಗಳು ಪಕ್ಷಿಗಳಂತೆ ಏರುತ್ತವೆ, ಗಾಳಿಗಳಂತೆ ಸುತ್ತುತ್ತವೆ ಮತ್ತು ಒಡೆಯುವ ತರಂಗಗಳಂತೆ ಅಪ್ಪಳಿಸುತ್ತವೆ. ಇವೆಲ್ಲವೂ ಸೂರ್ಯದೇವನವರನ್ನು ಚಲಿಸುವಂತೆ ಮಾಡುವ ಮತ್ತು ಆತ್ಮವನ್ನು ಕದಲಿಸುವ ಶಕ್ತಿಯ ಸ್ತುತಿಯಲ್ಲಿ ಅಡಗಿವೆ. ಆಧ್ಯಾತ್ಮಿಕ ಮಟ್ಟದಲ್ಲಿ ಈ ಮಂಡಲವು ಪವಿತ್ರ ಧ್ವನಿಯ ಮೂಲಕ ಪ್ರಾಣದ ಪ್ರಬೋಧನವನ್ನು ಸೂಚಿಸುತ್ತದೆ. ಸಾಧಕರು ಮಂತ್ರವು ಕೇವಲ ಶಬ್ದವಲ್ಲ ಎಂದು ಅರಿಯುತ್ತಾರೆ. ಇದು ಜೀವಂತ ಕಂಪನ ಮತ್ತು ಚೇತನವನ್ನು ಪರಿವರ್ತಿಸುವ ಶಕ್ತಿಯ ತರಂಗವಾಗಿದೆ. ಪ್ರಗಾಥ ಛಂದಸ್ಸಿನಲ್ಲಿ ಉಸಿರು, ನಾಡಿ ಮತ್ತು ಮನಸ್ಸು ಒಂದೇ ತಾಳದಲ್ಲಿ ಸಂಯೋಜಿತವಾಗುತ್ತವೆ. ಇಲ್ಲಿ ಜಾಗೃತಿಯು ಸ್ಥಿರವಾಗುವುದಿಲ್ಲ, ಅದು ಗಾಯನ ಮಾಡುತ್ತದೆ ಮತ್ತು ತನ್ನದೇ ಆದ ಉತ್ಕಟತೆಯಿಂದ ಏರುತ್ತದೆ. ಹೀಗೆ ಈ ಮಾರ್ಗವು ಧ್ವನಿಯ ಸಾಧನೆಯಾಗುತ್ತದೆ. ನೀವು ಮಂತ್ರವನ್ನು ಪಠಿಸುವುದಿಲ್ಲ, ಮಂತ್ರವೇ ನಿಮ್ಮನ್ನು ಪಠಿಸುತ್ತದೆ. ನೀವು ಛಂದಸ್ಸನ್ನು ಹಿಂಬಾಲಿಸುವುದಿಲ್ಲ, ಛಂದಸ್ಸೇ ನಿಮ್ಮನ್ನು ಸಾಗಿಸುತ್ತದೆ. ಮತ್ತು ಆ ಸಾಗಣೆಯಲ್ಲಿ ನೀವು ಧ್ವನಿ ಮತ್ತು ಮೌನ ಹಾಗೂ ಚಲನೆ ಮತ್ತು ನಿಶ್ಚಲತೆ ಇವೆರಡನ್ನೂ ಮೀರಿ ನಿಲ್ಲುವ ಸ್ಥಾನವನ್ನು ಸ್ಪರ್ಶಿಸುತ್ತೀರಿ. ಗಾಯನ ಮಾಡಿರಿ, ಉನ್ನತದೆಡೆಗೆ ಏರಿರಿ. ಛಂದಸ್ಸು ನಿಮ್ಮನ್ನು ಇಂದ್ರದೇವನವರು ವಾಸಿಸುವ ಸ್ಥಾನಕ್ಕೆ ಸಾಗಿಸಲಿ. ಅದು ಜೀವಂತ, ಪ್ರಜ್ವಲಿಸುವ ಮತ್ತು ಅಜೇಯವಾಗಿದೆ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಮಾಚೀಧನ್ಯದ್ವಿಜಂ ಸದಧಾಯೋ ಮಾರೀಷಣ್ಯತ ಇಂದ್ರನಿಸ್ಸೋದಾರುಷಣಂ ಸದಾ ಸುತೆ ಮುಹುರುಕ್ಷಾಚ ಸಂಸತ ಅವಕ್ರಕಿರಣಂ ವೃಷಭಂ ಯಥಾಜುರಂಗಾನ್ನ ದರ್ಶನೀಸಮಂ ವಿದ್ವೇಷಣಂ ಸಂವನನೋ ಭಯಂಕರಂ ಮಂಹಿಷ್ಠಮುಪಯಾದಿನಂ ಯಚ್ಚಿದ್ವಿತ್ವಾ ಜನಾಃ ದಿವೇನಾನಾಭವಂತಭೂತಯೇ अस्माकं ब्रह्मेदमिन्द्रभूतुदेहा विश्वा च वर्धनम् विदर्तोर्यन्ते मघवन् विभस्योर्यो विभोजनानाम् उपक्रमस्वपुरोपमाभरवाजन्येष्टमूर्तये महेशनत्वामद्रिवः परा शुल्काय देयाम्। न सहस्राय नायुताय वज्रिवो न शताय शतामघ। अस्याङ्गिन्द्रासि मे पितुरुदभ्रातुरभुञ्जः। माता च मे शतयतः समावरोधस्वनाजनाधसे। कुते यथक्वेदसि पुरुत्रा सिद्धिते मनाः। अलर्षियुध्मखजगत्पुरन्दरप्रगायत्रागासिषुः। प्रास्मै गायत्रवर्तत भावादुर्यः पुरन्दरः। याभिः काण्वस्योपबर्हिरासनं यासद्वज्रीबृहत्पुराः। एते सन्ति रसग्विनः स्वरिणो ये सहस्रिणाः। अश्वासो ये ते वृषणो रघुद्रुभस्तेभिर्नस्तो जमागहि। आत्वा अद्य च बद्धुगां भुवेगा यत्र वेपसम्। इन्द्रम् धेनुम् सुदुघामन्यामिरमुरुधा रामरङ्कृतम्। यत्तुदत्सूरजेतसं वङ्को वातस्य बन्दिना। वहकुत्समार्जुनेयम् सचक्रधोत्सरद्गन्धर्वमस्कृतम्। यऋतेजीतविसृषः पुरा यतृभ्य आदृताः। सन्धाता सन्धिमघवा विष्कृतम् पुनः। मा भूमरिष्याजिवेन्द्रत्वतरणायिव। वनानि प्रजिहितान्यद्रिवो दुरोणासो अमन्महि। अमन्महीरनासवो नुग्रासश्चरित्रहन्। सकृत्सुरे महतासूरराधतानुस्तोमम् मुदीमहि। यदि स्तोमः मम श्रवदस्माकमिन्द्रमिन्द्रवः। शिरः पवित्रम् ससृवान् स आसवो बन्धम् दुरुग्र्यावृधाः। आत्वा अद्य सदस्तु किं भावादुःसख्युरागहि। उपस्तुतिर्मघोनाम् मृत्वा वत्पधादेवस्मिदृष्टुजनिम्। सोताहि सोममद्रिभिरेमेन मत्सुधावत। गव्यावस्त्रेव भासयन्तयन्नरो निर्धुक्षन् भक्षणाभ्यः। अधग्नो अधवादिवो बृहतो रोचनादधि। अयावद्धस्वतन्वा गिरा मम जाता सुक्रतो वृण। इन्द्राय सुमलिन्दमं सोमं सोतावरेण्यम्। शक्रयेणं दीपयद्विश्वया धियाहिं बाणं नवाजयम्। मात्वा सोमस्य गल्दया सदा याचन्नहं गिरा। भूर्णिम् मृगम् न सवनेषु चक्रुधम् कलीशानन्दयाजिषत्। मदेनेषितम् मदमुग्रमुग्रेण शवसा। विश्वेषाम् वरुदानम् मदच्युतम् मदेविष्पादराजिनः। सेवा देवार्या पुरुदेवो मत्ताय दासुषे। सदन्वदे च स्तुवदे च रासते विश्वगोर्तो अरिषुरः। येन्द्रयाहिमत्सयत्रेण देवराधसा। तरो न प्राश्युतरम् सपीतिभिरासोमेभिरुस्थिरम्। आत्वा सहस्रमासतं युक्ता रथे हिरण्यये। ब्रह्मयुजो हरय इन्द्रकेशिनो वहन्तु सोमपीतये। आत्वा रथे हिरण्यये हरी मयूरसेव्या। इति पृष्ठावहताम् मध्वो अन्धसो विलक्षणस्य पीतये। विभात्वा अस्य कर्मणः सुतस्य पूर्ववायिव। परिष्कृतस्य रतिन यमासुतिष्ठारुर्मदाय पच्यते। एको अस्ति दंसना उग्रो अभिव्रतैः। गमत्सरिप्रीणजोषरागबद्धवन्नपरिवर्जति। त्वं वरं च रुक्ष्मं वधैः सृष्टस्य सम्प्रीणक्। त्वम्भानुचरो अधद्विदायिन्द्रहव्यो भुवाः मम त्वासूरमुदीते मम मध्यन्तीरे दिवः मम प्रभित्वे अपि सर्वरेव सवास्तोमासो अवृत्सत सुहि देवम् दृष्टासो मघोनाम् इन्दिरास्वः प्रपथी परमज्यामघस्य मेध्यातिथे आयरस्वान्वदश्रद्धयाहम् रथेरुहम् उत वामस्य वसूनश्चिकेतयो अस्ति याद्वः पशुः यरिद्रामह्यम् मामहे सहत्वजाहिरण्यया येन विश्वान्यभ्यस्तु सौभगासङ्गस्य स्वनद्रथः अधप्रायो गिरतीदासभन्यानासङ्गो अग्ने दशभिः अधोक्षणोदसमह्यम् वृषम् नराजीवसरसो निरतिष्ठन् अन्वस्य स्थूलम् ददृशे पुरस्तादरस्तपूर्वरम्भमाणः तस्वतीनार्यभिचक्ष्याह सुभद्रमर्यभोजनम् बिभर्षि। इदम् वसो सुरान्धः पिबासपूर्णमुदरम् अनाभयम् रतिमाते त्रिभिर्भूतस्तुतो अस्मै रव्यो वारैः परिभूतः अश्वो न निक्तो नदीषु तं तेजवम् यथा गोभिः स्वादुमकर्म श्रीणन्ताः इन्द्रत्वास्मिन् सधमादे इन्द्रवित्सोमवाजेक इन्द्रः सुतपा विश्वायुः अन्तर्देवान्मत्यांश्च नयम् शुक्रो न दुराशीर्न द्रक्रापूर्व्यजसम् अपस्पृण्वरे सुभार्दम् गोभिर्यदि मन्ये अस्मन् मृगन्नव्रामृगयम् ते अभिक्षरम् दिधेतुभिः त्रय इन्द्रस्य सोमाः सुदासः सन्तु देवस्य स्वेक्षरे सुतपाम्नाः त्रयः कोशासश्चोदन्ति तिस्रश्चं वा अश्वपूर्णाः समाने अधिभार्मन् शुचीरसिपुरुनिष्ठाः क्षीरैर्मध्यदासीर्तः दध्नामन्दिष्ठः शूरस्य इमेत इन्द्रसोमास्तीव्रा सुदासाः शुक्रा आशिरम् याचन्ते ताम् आशिरम् पुरोडासमिन्द्रेवम् सोमम् श्रीणीः रेवन्तम् हित्वा शृणोमि हृत्सुपीतासो युध्यन्ते दुर्मदासो न सुरायाम् ऊधर्मनग्नाचरन्ते देवान्यद्रेवतस्तोता स्यात्पावतो मघोनाः रेदुहैव श्रुतस्य उक्थम् च न सचलानमगोरविराजीकेत न गायत्रम् गीयमानम् मान इन्द्रबीजन्मवेमादर्धदेवरादाः शिक्षा सजीवस्वजीभिः भजवत्वादर्था इन्द्रत्वायम् तस्सहायः अन्वा उक्तेभिर्जरन्ते नघे मन्यतापवनवज्रिन्नवसो न विष्टौ तवेदस्तोमम् जिगेत इच्छन्ति देवाः शृण्वन्तम् न स्वप्नाय स्पृहयन्ति यन्ति प्रमादमदन्द्राः मोढप्रयाहिमाजेभिर्माहृणीथा अभ्या अस्मान् महान् इव युवजानिः मोष्वा अद्य दुर्घणावान् सायङ्करदारे अस्मत् श्रीरजीवजामाता विद्माह्यस्य वीरस्य भूरिजावरीं सुमतिम् ऋषुजातस्य मनांसि आदोषिम् जगन्वमन्तम् नघाविद्वदवसानात् यशस्तरम् सदनमूदेः। ज्येष्ठेन सोदरिन्द्राय सोमम् धीराय शक्राय भराभिबन्नर्याय यो वेदिष्ठो अव्यतिष्वस्वावन्तम् चरितृभ्यः वाजम् स्तोतृभ्यो गोमन्तम् अन्यम् पञ्चवित्सोदाराधावधमद्याय सोमम् वीराय शूराय मातावृत्रः सुतमाघागमनारे अस्मत् नियमते शतमूर्तिः एष ब्रह्मयुजा धग्मावक्षतः सखायम् येभ्यः श्रुतम् गिर्वाणसम् स्वादवः आयाहि सीताः सोमा आयाहि श्रीवस्तुती नायमच्छा सधमादम् सुतस्तया स्वाबद्धम् विमहे राधसे गृह्णाय इन्द्रकारिणम् बृहन्ताः इतस्तयास्ते गिर्वाहमुक्तानि तत्र धीरे देवेदेवोर्निर्वादाङ्गे गोवज्रहस्तः सनादवृत्तोदयते हन्तावृत्रम् दक्षिणेनेन्द्रः पुरोपुरुहूतः महान् महीभिः यस्मिन् विश्वास्तर्षणय उदच्छौत्नाद्र्यांसि अनुघेन्मन्दीमघोनाः एष एतानि चकारेन्द्रो विश्वायोति शृण्वे वाजदा वा मघोनाम् प्रभर्तारथम् गव्यन्तमपाराच्छिद्यमवति इनोपसुतरिगूढा सनीता विप्रो अर्वद्भिर्हन्ता वृत्रम् नृभिः शूराः सत्योः पिता विधन्तम् यजद्वैरम् प्रियमेधा इन्द्रम् सत्राजामनसा यो भूत्सोमैः सत्यमद्वा गाधस्रवसं सत्त्वादिं स्रवस्कामम् पुरुत्मानम् कण्वासो गातवादिनम् यदृते दिग्गास्पदेभ्यो दात्सकागभ्यस्त्रीवान् ते अस्मिन् कामश्रीयन् इत्थाधीवन्तमद्रिवः काण्वम् मेध्यादिधिम् मेषो भूतोऽभियन्नराः शिक्षा विभिन्दो अस्मै चत्वार्ययुधाददत् अष्टापरसहस्रा उदरुच्येपयोधा माकीर्णस्य ऋणित्वनाय वामहे विवासुतस्य रसिनो मत्सानयेन्द्रगोमातः आविर्नो बोधितमाद्यो वृधे येऽस्मान् आवन्तु ते धियाः भूयामाते सुमतौ वाजिनो वयम् मानस्तरभिमानये अस्मान् चित्राभिरवतादृष्टिभिरानः सुम्नेषु याय इमावत्वा पुरूपसो गिरो वर्धम् तुजामम पावकवन्नासुजयोऽभिपस्तियोभिस्तोमीरमुषत अयम् सहस्रमृषिभिः सहस्कृतसमुद्रजीवप्रदे सद्यस्यो अस्य महिमा गृणे सवो जिज्ञेषु विप्रराज्ये इन्द्रविद्देवतादय इन्द्रम् प्रयत्यध्वरे इन्द्रम् समीके वरिणो हवामह इन्द्रम् धनस्य साधये इन्द्रो बह्नारोदसीपप्रथस्य इन्द्रः सूर्यमरोचयत् इन्द्रे हरिसाभराणि सुभारास इन्द्रवः अभित्वा पूर्वपीतय इन्द्रस्तोमेभिराजवाः समीचीनासर्वस्रवस्वरम् रुद्रागृह्णन्तपूर्यम् अस्येन्द्रो वावृधे वृष्यम् सभोमदे सुतस्य विष्णानि। अद्यातमस्य महिमानमायवो नष्टुवन्ति पूर्वथा। तत्त्वायामि सुवीर्यम् तद्ब्रह्म पूर्वचित्तये। येनातिथिभ्यो गृहभेदनेन हितेन प्रस्कन्वमावीथ। येना समुद्रमसृजो महीरवसरिन्द्रकृष्णिदेवाः। सद्यश्च अस्य महिमानसमनसेयम् क्षोणीरनुचक्रये। श्रद्धीनमिन्द्रयत्वा रयिम् यामि सुवीर्यम्। सद्धिवादाय प्रथमम् शिवासते सद्धिस्तोमाय पूर्व्य। श्रद्धीनो अस्य यद्ध पौरमाविधर्येन्द्रशिवासरः। सद्धियथावृषभम् श्यावकम् कृपमिन्द्रप्राभस्वर्णरम्। कर्णव्यो अधसीनाम् पुरोगृणीतमर्त्याः। महेन्द्रस्य महिमानमिन्द्रियम् स्वगृह्णन्त आनसुः। कदुस्तुवन्त हृदयन्त देवतर्षिः को विप्राहोहते। कदाहवम् अघवन्निन्द्रशृण्वतः कदस्तुवत आगमः। उदुत्ये मधुमत्तमागिरस्तोमासैरते। तत्राजितो धनसा अक्षीणोदयो वाजयन्तो रथादिव। हन्वादिव भृगवः सूर्यादिव विश्वमिद्धीतमानसुः। इन्द्रम् स्तोमेभिर्महयन्त आजवः प्रियमेधासो अस्वरन्। युक्ष्वाहिवृत्रन्तमहरीन्द्रपरावताः। अर्वाचीनो मघवन् सोमपीतय उग्रऋष्वेभिरागहि। इमे हि ते कारवो वावसर्धिया विप्रासो मेधसादये। सर्वं नो मघवन्निन्द्रगिर्वणो वेणो न श्रीमधीहवम्। निरिन्द्रबृहतीभ्यो वृत्रम् धनुभ्यो अस्फुरः। निरर्बुदस्य मृगयस्य मालिनो निः पर्वतस्य गायः। निरग्नयो रुरुधर्निरुसूर्यो निःसोम इन्द्रियो रसाः। निरन्तरिक्षादधमो महामहिम् गृहेन्द्रवंस्यम्। यं मेरुरिन्द्रो मरुतः पाकस्थामागौरयाणः। विश्वेरात्मनाथोऽधिष्ठमुपेव दिविधावमानम्। रोहितम् मे पाकस्थामासुरम् रक्षप्राम्। अदाद्रायो विबोधनम्। यस्मा अन्येतस प्रतिदुरम् वहन्ति वह्नयः। असंवयो न तुभ्यम्। आत्मा विदुस्तनूर्वासवोजोदाभ्यञ्जनम्। तुरीयनिद्रोहीतस्य पाकस्थामानम् भोजम् दातारमब्रवम्। यदिन्द्रप्रागवागुधन्यग्वाहूयसे नृभिः। इमा पुरुषोतो अस्यानवेशि प्रसद्धदुर्वसे। यद्वारुमेरुषमेस्यावके कृपैन्द्रमादयसे सदा। अन्वासस्वा ब्रह्मभिस्तोमवाहस इन्द्रायच्छम् जागहि। यथा गौरो अपागृहम् दृश्यन्नेत्यवेरीणम्। आवित्वेन प्रवित्वे पूजमागहि कण्वेषु सुसजापिव। मन्दम् दत्तामघवन्निन्द्रेन्दमोराधोरेयायसुन्वते। आमुष्यासोमामुषिवश्चमूसुतम् ज्येष्ठम् तत्रधिषेसवाः। प्रचक्रे सहसा सहो बभञ्ज मन्युमोजसा। विश्वेत इन्द्रवृतनायवो यहो निवृक्षायिव येमिरे। सहस्रेणेव सदते यवीयुधाय स्थानलुपस्तुतिम्। पुत्रम् क्रीडते सुवीर्ये दास्नोति नममुक्तिः। माभे ममाश्रमिष्मोग्रस्य सख्येतव। महत्ते विष्णोऽभिलक्ष्यम् कृतम् रस्येम दुर्वसंयुम्। हव्यामनुस्फिग्यम् वावसे विभानदानो अस्य रोषति मध्वासमृतकासारहेण धेन वस्तूयमे इन्द्रवापिव अश्वीरजीवो रूपयुज्ञो माङ्गिरिन्द्रतेजसा स्वात्रराजाविरसासचेतसा विश्वोदनिष्यन्नभवानमागहिविभासोमम्बसाङ्कनो निमेघमानो मघवन्दिवे जीवोजिष्ठम् सः अध्वर्यो द्रावया त्वम् सोममिन्द्रः पिबासति उपनूनम् युयुजे वृषणाहरि आच जगामवृत्रः स्वयम् वित्समन्यते दासुनिर्जनो यत्रा सोमस्य दृम्पसि इदम् ते अन्नम् युज्यम् समुक्षितम् तस्येहि प्रद्रवापिब चेष्टायाध्वर्यवः सोममिन्द्राय सोतन अधिब्रध्नस्याद्रजो विचक्षते सुन्वन्दो दास्वध्वरम् उपनध्नम् आवातावृषणाहरी इन्द्रमपसु वक्षतः अर्वाञ्चम् त्वाहत्नयोध्वरसृजो वहन्तु सवनेतुप भूषणम् वृणीमहे युज्याय पुरूवसम् ससक्रशिक्षपुरुहूतनो धिया तुजे राजो विमोचन सन्नस्तुतिः भुरुजोरिवक्षुदम् रास्वराजो विमोचन वेदन्नस्तु वेदमुस्त्रियम् वसुयन्तम् हिनोषि मत्यम् देवि त्वा पूषन् वृञ्जसेवेभिस्तोदवाघृणे तदस्य वेम्यरणम् हि तद्वसोऽस्तुषे वज्रायसाम्ने परागाभोजवसङ्कच्चिदाघृणे नित्यम् रेक्नो अमर्त्य अस्माकम् पूषन्नपिता शिवो भवम् विष्ठो वाजसादये स्थूरम् राधः सदा स्वम् कुरुङ्गस्य किमिष्टिषु राज्ञस्त्वेषस्य सुभगस्य रातिषु दुर्वसेषु मन्महि दीभिः सादानि काण्वस्य वादिनः प्रियमेधैरभिभियूभिः षष्टिम् सहस्रानुनिर्मजामजे निर्जोथानि गवामृषीः वृक्षाश्चिन्मे अभिपित्वे आरारणुः गाम् भजन्त मेहनाश्वम् भजन्त मेहना दूरादिहे भजत्सत्यरुणत्सुरसिस्विगत् विभानुम् विश्वधातनत् नृवद्दस्रामनोयुजारथेन पृथुपाजसा सचेते अश्विनोषसम् विवाभ्याम् वाजिनीवसु प्रतिस्तोमा अनुक्षत वाचम् दूतो यथोऽभिषे पुरुप्रियाणभूतये पुरुमन्द्रापुरूपसु सुषेकन्वासो अश्विना मङ्गिष्ठावाजसातमेषयम् ता बृहस्पती गन्ताराधासुषो गृहम् तासु देवाय दासुषे सुमेधामवीतारिणी हृदैर्गव्योजिमुक्षतम् आनस्तो ममुपद्रवतूयम् सेनेभिरासुभिः जातमश्वेभिरश्विना येभिस्तिस्रः परावतो दिवो विश्वाः निरोचना त्रीन् उत नो गोमधीरकुतसाधीरगर्विता विपथः सातयेषितम् आनो गोमन्तमश्विना सुवीरम् सुरथम् रयिम् गूढमस्वावधीर्षाः वावृधानासु भस्मधीरस्वाहिरण्यवर्तनी विपरम् सोम्यम् मधु अस्मभ्यम् वाजिनीवसु मघवद्भ्यश्च छर्दिर्यम् दमदाभ्यम् निरब्रह्मजनानाम् याविष्टम् तु यमागतम् मोष्वा अन्याम् उपारतम्। अस्य पीबतमश्विना युवम् मदस्य चारूणः मध्वो राधस्य धिष्ण्या। अस्मे आवहतम् व्ययम् शतवन्तम् सहस्रिणम् पुरुक्षम् विश्वधारितम् पुरुत्रादिधिवाम् नरा विह्वयम् ते मनीषिणाः वागद्भिरश्विनागतम् जनासो वृत्तपर्युषो हविष्मन्तो अलङ्कृताः युवाभ्रवन्ते अश्विना। अस्माकमद्यवामयम् सोमो वाहिष्ठो अन्तमः युवाभ्याम् भूत्वश्विना। यो वाम् मधुनो धृतिराहीतो रथदर्शने ततः पिबतमश्विना। तेन नो वाजिनी वसूपस्वे तोकायसङ्गवे वहतम् पीबधीरिषाः उतनो दिव्यायुषबुतसिन्धोऽङ्ग्रहर्विदा अपद्वारेव वर्षतः अधावान्तौग्यो विधत्समुद्रे जहितो नरा यद्वां रथो विभिष्मदाद् युवं सत्यावीरिप्ताय हन्ये शश्वदूतीर्दशस्यतः अभिरायादमोतिभिर्नव्यासीभिः सुषस्तिभिः यद्वां मृषण्वसूहुवे यथा चित्कण्वमागतम् प्रियमेधमुपस्तुतम् अत्रिम् सिञ्चारमश्विना यथोदकृत्वेदनेम् शृङ्गोष्वगस्त्यम् यथा वाजेषु शोभतिम् एतावत्त्वाम् मृषण्वसूवतो वा भूयो अश्विना कृणन्तः सुम्नमीमहे रथम् हिरण्यबन्धुरम् हिरण्याभीषुमश्विना आहिस्थासोदिविस्पृशम् हिरण्ययीवाम् प्रभीरीषा अक्षो हिरण्ययाः उभाचक्रा हिरण्यया। तेन नो वाजिनी वसूपरावतश्चिदागतम् उभेवाम् सुष्टुतिम् मम आवहेसे परागात् पूर्वीरस्मन्दावश्विना यशोदासीरमत्या आनो अर्जुनैरास्रवोऽभिराजातमश्विना पुरश्चन्द्राणा सत्या एषवाम् पृषत्सवो वहन्तु पर्णिनाः अच्छास्वध्वनजनम् रथम् वामनुगाय संयैषा वर्तते सः न चक्रमभिबाधते हिरण्ययेन रथेन द्रवत्पाणिभिरश्वैः बीजवनाना सत्या युवम् मृगम् जागृवाम् संसरतो वावृण्वसु तानः कृङ्कमिषादयम् कामे अश्विनागतीनाम् विद्यातम् नवानाम् युहादिचैत्यक्रतुशतमुष्ट्राणाम् ददत्सहस्रादशगुणाम् यो मे हिरण्यसन्दृशोदशराज्ञो अमम् हत अधस्पदायिचैत्यस्य कृष्टयश्चर्मम् न अभितो जनाः मायीरेणापथागात्ये नेमेयन्ति चेतयाः अन्यो नेत्सूरिरोहते भूरियावत्तरो जनाः। महान्द्रोज ओजसा पर्जन्यो वृष्टिमान् इव सोमैर्वत्सस्य वावृधे प्रजामृतस्य विप्रतः प्रयद्भरम् तमह्नयः विप्रातस्य वाहसा कण्वा इन्द्रम् यदक्रतस्तोमैर्यज्ञस्य साधनम् यामिब्रूपदायूधम् तमस्य मन्यवे विशो विश्वानमन्दकृष्टयाः समुद्रायेव सिन्धवः ओजस्तदस्य दित्विषबुधे यत्समवर्तयत् इन्द्रश्चर्मेव रोदसी विचिद्भद्रस्य रोधतो वज्रेण शतपर्वणा। शिरो बिभेदवृष्णिनाः। इमा अभिप्रणोनुमो विपामग्रेषु धीतजाः। अग्नेः शोचिर्न जिद्युताः। गुहा सतीरुपत्मना प्रयच्छोचम् दधीतजाः। कण्वादस्य धारया प्रतमिन्द्रणसीमहिरयिम् गोमन्तमश्विनम्। प्रब्रह्म पूर्वचित्तये अहमिद्धिविदुष्परि मेधामृतस्य जग्रभ। अहम् सूर्य इवाजनि। अहम् प्रत्नेन मन्मनागिरः शुम्भामि कण्ववत्। येनेन्द्रस्वष्ममिद्धे ये त्वामिन्द्रणदुष्टुपुरुषयो ये च दुष्टुवः। ममेत्वर्धस्वसुष्टुतः। यदस्य मन्युरध्वनि द्विरत्रम् पर्वसो रुजन्। अपः समुद्रमैरायत्। निदुष्ण इन्द्रधर्मसिं वज्रम् जघन्थरस्य वि। ऋषाह्यग्रशृण्विषे न द्याव इन्द्रमोजसानान्तरिक्षाणि वज्रिणम्। न विव्यजन्त भूमायः। यस्य इन्द्रमहीरपस्तभूयमान आसयत्। नितम् वज्रासु तिस्नथः। य इमे रोदसी मही समीची समजग्रभीत्। तमोभिरिन्द्रतम् गुहः। य इन्द्रजराजस्त्वा भृगवो ये च दुष्टुवः। ममेदुग्रश्रुधीहवम्। इमास्त इन्द्रकृष्णयो घृतम् दुहत आशिरम्। येनादस्य विद्युषीः। या इन्द्रप्रस्वस्त्वा गर्भमचक्रिरन्। परिधर्मे सूर्यम्। त्वामिच्छवदस्पदे कण्वा वृक्षेण वावृधः। त्वाम् सुदास इन्द्रवः। तवेदिन्द्रप्रणीतिषूतप्रशस्तिरद्रिवः। यज्ञो वीरम् दसाय्याः। आन इन्द्रमहीमिषम् पुरम् न दर्शि गोमतीम्। उत प्रजाम् सुवीर्यम्। उदत्यदास्वश्यम् यदिन्द्रनाहूषीष्वा। अग्रे भिक्षुप्रदीदयत्। अभिव्रजन्नदग्निषे सूरामुपाकचक्षसम्। यदिन्द्रमृळयासिनः। यदङ्गतविषीयद इन्द्रप्रराजशिक्षितीः। महाबालमोजसा। हविष्मजीर्विष उपब्रुवत भूतये। पुरुद्रजसमिन्दुभिः। उपह्वरे गिरीणाम् सङ्गते च नदीनाम्। धिया विप्रो अजायत। अतः समुद्रमुद्वतश्चिकित्वा अवपश्यति। यतो विपानये जाति। आदिप्रत्रस्य रेतसो ज्योतिष्पश्यन्ति वासरम्। परो यजिध्यते दिवा। कण्वासेन्द्रते पतिम् विश्वे वर्धन्ति पौंस्यम्। उतोषविष्ठवृष्ण्यम्। इमाम् मा इन्द्रदुष्टुतिम् जुषस्व प्रसुमामव। उत प्रवर्धयामतिम्। उत ब्रह्मण्या भयम् तुभ्यम् प्रवृद्धवद्रिवः। विप्रादक्ष्मजीवसे। अभिकण्वा अनूषता न प्रवता यतीः। इन्द्रम् वनन्वतीमतिः। इन्द्रमुक्तानि वावृधः समुद्रमिव सिन्धवः। अनुत्तमन्युमजरम्। आनो याहि परावतो हरिभ्याम् हर्यताभ्याम्। इममिन्द्रसुतम् पिब। त्वामिद्वृत्रहन्तमजनासो वृत्तबर्हिषः। हवम् देवाजसादये। अनुत्वा रोदसी भुवे शरणन्नवर्चेतसम्। अनुसुबानास इन्द्रवः। मन्दस्वासुस्तन्नरभुतेन्द्रसर्जनावति। मत्स्वा विवस्वतो मती। वावृधानौपद्यविवृढा भज्यरोरवीत्। वृत्रहा सोमपातमः। ऋषिर्हिपूर्वजा अस्येकैषाः नमोजसा। इन्द्रजोष्पूयसे वसु। अस्माकं त्वा सुताम् उपवीतपृष्ठा अभिप्रजाः। शतं वहन्तु हरयः। इमां सुपूर्यां धियं मधोर्घृतस्य पिप्युषीम्। कण्वा उक्थेन वावृधुः। इन्द्रमिद्विमहीनां मेधे वृणीतमर्त्याः। इन्द्रं सनिष्युरूतये। अर्वाञ्चं त्वा पुरुष्टुतप्रियमेधस्तुता हरी। सोमपेयाय वक्षतः। शतमहं गिरिन्दिरे सहस्रं वर्षावाददे। राधां स्याद्वानाम् त्रीणि शतान्यर्वतां सहस्रादशगोनाम् चतुष्पज्राजयाम्ने उदानक्कलुहोदिममुष्ट्राम् च दुर्युजो दधत्। प्रवसायाध्वं जनम् प्रयत्वश्रेष्ठभवितमरुतो विप्रो अक्षरत्। पर्वतेषु राजथ जङ्गदभिधीयवो यामं शुभ्राजिध्वम्। निपर्वताः सत उदीरयन्त वायुभिर्वास्रादः कृष्णीमातरः। युक्षन्त विद्युषीविषम्। पवन्ति मरुतो मिहं प्रवेपयन्ति पर्वतान्। यद्यामयान्ति वायुभिः। नियद्यामायवो विगिर्निसिन्धवो विधर्मणे। महे कृष्णाजये मिरे। युष्मान् उनक्तमूतये युष्मान् दिवाहवामहे। युष्मान् रयत्यध्वरे। उदुत्ये अरुणप्सवश्चित्रायामेभिरीरते। वास्रा अधिष्णुना दिवः। सृजन्ति रश्मिमोजसा पन्थां सूर्याय यातवे। ते भानुभिर्वितस्थिरे। इमां मे मरुतो गिरामिमं सोममृभुक्षणः। इमं मे वनताहवम्। त्रीणि श्रीकृष्णायो दुःखे वज्रिणे मधु। उत्सङ्कबन्धमुद्रिणम्। मरुतो यद्धवो दिवः नायन्तो हवामहे। आदो न उपगन्तन। यूयं निष्ठासु दानवो रुद्रार्भुक्षणोदमे। उत प्रचेतसोपदे। आनो रयिं मदच्युतं पुरक्षं विश्वधायसम्। इयत्तामरुतो दिवः। अधीव यद्गिरीणां यामं शुभ्राजिध्वम्। स्वानैर्मन्दध्वयिन्दुभिः। एतावदस्ति तेषां सुम्नं भिक्षेतमर्त्याः। अदाभ्यस्य मन्माभिः। ये द्रप्साजीवरोदसीधमन्त्यनुवृष्टिभिः। उत्सं दुहन्तो अक्षीतम्। उदुस्वानेभिरीरथमुद्रथैरुदु वायुभिः। उत्सोमैः कृष्णीमातरः। येनावदुर्वसंयतुं येन कण्वं धनस्पृतम्। काले सुतस्य धीमहि। इमा भुवः दानवो घृतं न पिप्युषीरिषाः। वर्धान् काण्वस्य मन्मभिः। नूनं सुदानवो मदसा वृत्तबर्हिषः। ब्रह्मा कोपः सपर्यति। न हि पुरा स्तोमेभिर्वृत्तबर्हिषः। श्रद्धां हृदस्य जिन्वथ। समुद्रे महतीरपः सं क्षोणीसमुसूर्यम्। संवज्रं पर्वतो दधुः। वज्रं पर्वतो जयुर्विपर्वतां राजिनाः। चक्राणावृष्णिपुंस्यम्। अनुत्रतस्य युध्यतः सुष्मामावन्नुतक्रतुम्। अन्वेन्द्रं वृत्रतूर्ये। विद्युद्धस्ता अभिद्यवश्चिप्राः हिरण्ययीः शुभ्राव्यञ्जतश्रिये उशनायत्वरावदवुक्ष्णोरन्ध्रमयातन यौर्नचक्रदद्भिया आनो मखस्य धावने स्वैर्हिरण्यपाणिभिः देवासमुपगन्तन यदेषाम् बृहतीरथे बृहतिर्वहति रोहितः यान्ति शुभ्रारिणन्नपः सुषोमे सर्जनावत्यार्जीके पश्चावति ययुर्निचक्रजानराः कदा गच्छाधमरुदयित्रा विब्रह्मवमानम् मार्गीकेभिर्नाधमानम् कर्धनूनम् कधप्रियो यदिन्द्रमजहातन को वः सखित्ववोहते सहोर्षो वज्रहस्तैः कण्वासो अग्निम् मरुद्भिः सुषेहिरण्यवासीभिः कोटवृष्टप्रयज्यूनानम् यसे सुभिताय वृत्याम् चित्रवाजान् निरजश्चिन्निदीहते परुषानासो मन्यमानाः पर्वताश्चिन्नियेः विदे आक्षयावानो वहन्त्यन्तरिक्षेण पततः धातारस्तु पते मयाः अग्निर्हि पूर्यच्छन्दो न सूरो अर्चिषा ते भानुभिर्वितस्तिरे आनो विश्वाभिरूतिभिरश्विनागच्छतम् युवम् यस्राहिरण्यवर्तनीकरम् सोम्यम् मधु आनूनम् जातमश्विना रथेन सूर्यत्वचा भुजिहिरण्यपेशसा कवि गम्भीरचेतसा आयातम् नहुषस्पर्यान्तरिक्षात् सुवृत्तिभिः वाधो अश्विना मधुकण्वानाम् सवने सुतम् आनो यातम् दिवस्पर्यान्तरिक्षादध प्रिया पुत्रः कण्वस्य वाभिह सुषाव सोम्यम् मधु आनो यातमुपश्रुत्यश्विना सोमबीजये स्वाहा सोमस्य वर्धना प्रकवीधीतिभिर्नरा यच्छिद्धिवाम् पुनर्षयो जुहुरेव सेनरा आयातमश्विनागतमुखे माम् सुष्टुतिम् मम इवश्चिद्रोचनादध्यानो गन्तम् स्वर्विदा येभिर्वत्स प्रचेतसा स्तोमेभिर्हवनश्रुता किमन्ये पर्यासते स्मत्सोमेभिरश्विना पुत्रः कण्वस्य वामृषिर्गेर्भिर्वत्सो अविवृधत् आवाम् विप्रजिहावसे स्तोमेभिरश्विना हरिप्रावृत्रहन्तमातानो भूतम् मयो भुवा आयद्वाम् योषनारथमतिष्ठद्वाजिनी वसु विश्वान्यश्विना युवम् रथीतान्यगच्छतम् अतः सहस्रनिर्निजारथेनायातमश्विना वत्सो वाम् मधुमध्वचोऽसं श्रीकाव्यः कविः पुरुमन्द्रा पुरूवसो मनोतरारजीनाम् ॐ मे अश्विनाभिममभिमन्ये अनूषाताम् आनो विश्वान्यश्विना दत्तम् राधाम् सह्रया कृतम् न ऋत्वियावतो मानो रीरधतम् निते यन्नासत्यापरावति यद्वास्तो अध्यम्बरे अतः सहस्रनिर्निजारथेनायातमश्विना यो वाम् नासत्यावृषिर्गेर्भिर्वत्सो अवीवृधत् तस्मै सहस्रनिर्निजमिषम् धत्तम् घृतस्तुतम् प्रास्मादूर्जम् घृतस्तुतमश्विना गच्छतम् युवम्। यो वाम् सुम्नाय तुष्टवद्वसूयाद्दारुणस्पती। आनो गन्तम् विषादसेमम् स्तोमम् पुरुभुजा कृतम् नः सुश्रियो नरेमादातमभिष्टये। आवाम् विश्वाभिरुचिभिः प्रियमेधाहूषद राजम् नामध्वराणामश्वीनाजामहूतिषु। आनो गन्तम् मयो भुवाश्वीना सम्भुवा युवम्। यो वाम् विपन्यो धीतिभिर्गेर्भिर्वत्सो अवीवृधत्। याभिः कण्वम् मेधातिथिम् याभिर्वसम् दशव्रजम् याभिर्गोसर्यमावतम् ताभिर्नावतम् नरा याभिर्नरा प्रसदस्युमावतम् कृत्वेधने ताभिष्वा अस्मान्नश्विना प्रावतम् वाजसातये। प्रभाम् सोमासुवृत्रयो गिरो वर्धन्त्वश्विना पुरद्रावृत्रहन्तमातानो भूतम् पुरुस्पृहा। त्रीणि पदान्यश्विनोः राविस्सान्ति गुहाः परः कविऋतस्य पद्माभिर्वाग्जीवेभ्यस्परि। आनो नमस्विना युवम् वत्सस्य गन्तमवसे। रास्मै यच्छतमृगम् पृथुच्छर्दिर्युयुतम् या अरादयः। यदन्तरिक्षे यद्दिवि यत्पञ्चमानुषामनु नृम्णम् दद्धत्तमश्विना। ये वाम् संसाम् यश्विना विप्रासः परिमामृशुः एवेत्कान्वस्य बोधतम्। अयम् वाम् घर्मो अश्विना स्तोमेन परीषिच्यते। अयम् सोमो मधुमान् वाजिनी वसूजेन वृत्रम् जिगेदधः। यदप्सु यद्वनस्पतौ यदोषधीषु पुरुषम् ससाकृतम् तेन माविष्टमश्विना। सत्याभुरण्यथो यद्वा देवभिषज्यसाः। अयम् वाम् वत्सो मतिभिर्न विन्दते हविष्मन्तौ हि गच्छतः। आनो नमस्विनोर्ऋषिस्तोमम् चिकेतवामया। आसोमम् मधुमत्तमम् घर्मम् सिञ्चादथर्वणि। आनूनम् रघुवर्तनिम् रथम् तिष्ठासो अश्विना। आवाम् स्तोमाः इमे मम नभो न चुच्यवीरत। यदद्यवाम् नासत्योक्थैराजुच्यवीमहि। यद्वाणीभिरश्विनेवेत्काण्वस्य बोधतम्। यद्वाम् रक्षीवाम् उत यद्वाम् दीर्घतमाजुहव। पृथी यद्वाम् वैन्यः साधनेष्वेदे तथो अश्विना चेदयेथाम्। यातम् छद्दिष्ट्वा उदनः परस्त्वा भूतम् जगत्वा उदनस्तनूपा। वर्तिस्तोकायतनजायजातम्। यदिन्द्रेण सरथम् यातो अश्विना यद्वा वायुना भवतः समोकसा। यदादित्येभिर्ऋभुभिः सजोषसा यद्वा विष्णोर्विक्रमणेषु तिष्ठतः। यदद्याश्विना वहम् हुवे यवाजसातये। यत्प्रत्सुदुर्वणे सहस्रश्रेष्ठमश्विनो नवाः। आनूनम् जातमश्विनेवाहव्यानि वाम् हिता। इमे सोमासो अधिदुर्वसे यदा विवेकन्वेषु वामस। यन्नासत्यापराके अर्वाके अस्ति भेषजम्। तेन नूनम् विमदाय प्रचेतसा वत्सभिर्वत्साय यच्छतम्। अभुत्सु प्रदेव्या साकम् पाताहमश्विनोः। यावद्देव्या मतिम् विधातिम् मर्त्येभ्यः। प्रबोधयोषो अश्विना प्रदेवि सूनृते महि। प्रयज्ञहोतरानुषक्प्रमदायश्रवो बृहत् यदुषो यासि भानुनामं सूर्येण रोचते। आहायमश्विनो रथो भर्तिर्याति नृपाय्यम् यदा पीनासो अंसवो गावो न दुह्रबूधभिः यद्वा वाणीरनोषधप्रदेवयन्तो अश्विनाः तद्युम्नाय प्रसवसेन नृषाह्याय धर्मणे प्ररक्षाय प्रचेतसा यन्नूनम् धीभिरश्विना पितुर्योनाः निषीदथः यद्वा सुम्नेभिरुक्ष्या यत्सो दीर्घप्रसद्मनि यद्वा दोरोचरे दिवः यद्वा समुद्रे अध्याकृते गृहेत आयातमश्विना यद्वा यज्ञम् मनवे संमिमिक्षसु रेवेत्काण्वस्य बोधतम् बृहस्पतिम् विश्वान् देवान् अहं होभ इन्द्रा विष्णोः अश्विना वासुकेशसा यान् वा अश्विना हुवे सुदंससा गृभे कृता ययोरस्ति प्रणः सख्यम् देवेष्वध्याप्यम् ययोरधिप्रयज्ञा सूरे सन्ति सूरयाः यज्ञस्याध्वरस्य प्रचेतसा स्वधाभिर्या विभतः सौम्यम् मधु यदद्याश्विनावभाग्यत्प्राक्स्तोवाजिनीवसु यद्रव्यव्यनविदुर्वसे यदौ हुवे वामथमागतम् यदन्तरिक्षे वदतः पुरुभुजा यद्वेमे रोदसी अनु यद्वा स्वधाभिरधितिष्ठतो रथमदायातमश्विना। त्वमग्ने व्रतपासि देवामर्त्येष्वा त्वं यज्ञेष्वीड्याः त्वमाधिप्रशस्यो विदधेषु सहन्त्य अग्ने रतिरध्वराणाम् तत्त्वमस्मदवद्विषो युयोधिजातवेदः अदेवीरग्ने अरातीः अन्तिचित्सन्तमः यज्ञम् मर्तस्य रिपोः नोपवेषिजातवेदः मर्ता अमर्त्यस्य ते भूरि नाम मनामहे विप्रासो जातवेदसः विप्रम् विप्रासो वसे देवम् मर्तासभूतये अग्निम् वीर्भिर्हवामहे आदेः वत्सो मनोः यमत्परमास्य सधस्थात् अग्ने त्वाम् कामया गिरा पुरुत्राहि सदृङ्गशिविधो विश्वानुप्रभुः समत्सु त्वा हवामहे समत्स्वग्निमवसे वाजयन्तो हवामहे वाजेषु चित्रराधनम् रत्नो हि कवीर्यो अध्वरेषु सदाच्छहो दानं यश्च सत्सि स्वाञ्चाग्ने तन्वम् विप्रयस्वास्मभ्यम् च सौभगमाय जस्वा इन्द्रमपादमो मदस्सविष्ठचेतति येनाहं सिंहात्रिणं समीमहे येनादसग्भवद्रीगुं वेपयन्तं स्वर्णरणम् येनाः समुद्रमाविधातमीमहे येन सिन्धुं महीरपोरताङ्गिव प्रचोदयाः पन्थामृतस्य जातभेतमीमहे इमं स्तोममभिष्टये घृतं न भूतमद्रिवः येनानुसद्यवोजसा वपक्षीथ इमं जोषस्व गिर्वणः समुद्रजीव पिन्वते इन्द्रविश्वाभिरूतिभिर्वपक्षीथ यो नो देवः परावतः सखित्वराजमामहे। दिवो न वृष्टिम् प्रथयन् ववक्षीथ अपक्षुरस्य केतव उदवज्रोगभस्योः यत्सूर्यो न रोदसी अवर्धयत् यदि प्रवृद्धतत्पदे सहस्रम् महिषाम् अघाः आदित्य इन्द्रियम् महि प्रवावृधे इन्द्रः सूर्यस्य रश्मिभिर्निर्दधानमोषति अग्निर्वनेव सा सहि प्रवावृधे इयम् तरिन्द्रियावती धीतिरे दिनवीयसी पर्यन्ती पुरुप्रियामिनीतयित् गर्भो यज्ञस्य देवयः कृतम् पुनीत आनुषक् सोमैरिन्द्रस्य वावृधे विनीतयित् शरीर्मित्रस्य वप्रधरिन्द्रः सोमस्य पीतये राजीवासीव सुन्वते विनीतयित् यम् विप्राभुक्तवाहरोभिप्रमन्दुराजवाः घृतम् न विप्य आसन् घृतस्य यत् उतस्वराजे हरिः सोममिन्द्राय जीयनत् पुरुप्रशस्तभूतय ऋतस्य यत् अभिवह्नाय भूतयेनोषधप्रशस्तये न देव विव्रता हरिः ऋतस्य यत् यत्सोममिन्द्रविष्णभियद्वाघत्रिलाप्ये यद्वा मरुत्सुमन्दसे समिन्दुभिः यद्वा चक्रपरापति समुद्रे अधिमन्दसे अस्माकमित्सुतेरनासमिन्दुभिः यद्वासीसुन्वतो वृथो यजमानस्य सत्पते उक्ते वाजस्य रण्यसि समिन्दुभिः एवम् देवम् वोपस इन्द्रमिन्द्रम् गृणीषणि अथा यज्ञाय दुर्वणेर्जानतुः यज्ञेभिर्यज्ञवाहसम् सोमेभिः सोमपातमम् होत्राभिरिन्द्रम् वावृधुर्जानतुः महीरस्य प्रणीतयः पूर्वीरुतप्रशस्तयः विश्वावसो निरासुषेव्यानसुः इन्द्रम् वृत्राजगन्धर्वे देवासो दधिरे पुरः इन्द्रम् वाणीरणूषता समोजसे महान्तम् महिनावजयम् स्तोमेभिर्हवनश्रुतम् अर्कैरभिप्रणोपसमोजसे अजनम् विरिक्तो रोदसीनान्तरिक्षाणि वज्रिणम् अमानितस्य निद्विषे समोजसः यदिन्द्रवृतनाद्ये देवास्त्वादधिरे पुरः आदित्ये हर्यता हरीव वक्षतुः यदा वृत्रम् न देवृतम् नवसा वज्रिन्नवधीः आदित्ये हर्यता हरीव वक्षतुः यदा ते विष्णुरोजसा त्रीणि पदावि चक्रमे आदित्ये हर्यता हरीव वक्षतुः यदा ते हर्यता हरीव वृथा ते दिवे दिवे आदित्ये विश्वाभुवनानि निरे यदा ते मारुतेर्विशस्तुभ्यमिन्द्रनिले आदित्ये विश्वाभुवनानि निरे यदा सूर्यमहं दिवि शुक्रं ज्योतिर्धारयः आदित्ये विश्वाभुवनानि निरे इमां त्रयेन्द्रविप्रयतिभिः यामिं पदे बिभ्रतीं प्राध्वरे यदस्य धामानि प्रियेतनीलासो अस्वरन् नाभायज्ञस्य दोहना प्राध्वरे सुवीर्यं स्वस्यं सुखव्यमिन्द्रदधिरः होदेव पूर्वचित्तजे प्राध्वरे। इन्द्रस्तुते सोमेषु क्रतुम् पुनीतभुक्ष्यम् वृधे वृधस्य दक्षसो महाभिरः सप्रथमेभ्यो बलिदेवानाम् सदने वृधः पारस्वस्रवस्तमस्तमप्सुजित् तमः वाजसादज इन्द्रम् भराय सुष्मिणम् भवानस्तम्ने अन्तमस्तखा वृधे इयन्त इन्द्रगिर्वणो राधिः क्षरजिसुन्पदः मन्दानो अस्य बर्हिषो विराजति नूनम् तदिन्द्रदद्धिनो यत्त्वा सुन्वन्तजीमहे रजिन्नश्चित्रमाभरा स्वर्विदम् सोदायत्ते विदर्शनिरधिप्रदर्धयद्गिराः भजा जीवानो रोगते जुषन्त यत् रत्नवज्रनजागिरशृणुधीज ऋतुर्हवम् मदे मदेव पक्षिता कृत्वने क्रीडनन्दस्य लोटृता बोधप्रपदायतीः अयाधियाय उच्यते पदर्दिवः कुतोपदिर्य उच्यते कृष्टीनामेकयिद्वशी नमो वृथैरवस्युभिः सुतेरण प्रदक्षिणा गन्तारादादुषो गृहन्नमस्विनाः सूतजानो महे मते स्वेभिः आयाहि यज्ञबाधुभिः इन्द्रदविष्टसत्पते दजम् गृणत्सु धारय रवःसूरिभ्यो अमृतम् वसुत्वनम् हवे स्वादुरगुदिते हवे मध्यन्दिने दिवः जुषान इन्द्रसप्तेभिर्नवागहि आदुगहि प्रतद्रवभत्स्वातु तस्य गोपतः सन्तम् तनुष्वपूर्यम् यथा विदे यच्छक्रादीपरावति यदर्भावति वृत्रहन् यद्वा समुद्रे अन्धरो विदेदधि इन्द्रम् वर्धन्तु नो गिर इन्द्रम् सुतास इन्दवः इन्द्रे हविष्मदेर्विशो अरामिषुः अमिद्विप्रा अवस्यवः प्रवत्सतीभिरूतिभिः इन्द्रम् क्षोणीरवर्धयन् वयाजीव त्रिकदृगेषु देवासो यज्ञमत्नत तमिद्वर्धन्तु नो गिरः सदा वृधम् सोदायते अनुव्रतभुक्ताङ्ग्रे दधे सुचष्पावकमुच्यते सो अद्भुतः तदैररुदस्य जयत्वम् रत्नेषु धामसु मनो यत्राविदद्धर्विते दशः यदि वे सख्यभावदिवस्य पाक्ष्यम् गतः एष विश्वादिद्विषो अतारिम रात इन्द्रगिर्वणस्तोता भवादिसन्तमः कदा लोकम् अस्येव दतः उदरे दुष्टुदाहरीवृषणावहतो रथम् अतिर्यस्य मदिन्तमम् यमीमहे तमीमहे पुरुष्टुतम् जह्वम् व्रत्राभिरोतिभिः निबर्हिषि प्रियेतदधद्विता वर्धस्वादुपुरुष्टुदर्हिष्टुताभिरोतिभिः दुःखस्य विक्तिषीमिषमवाचनः इन्द्रत्वमविदेजधीत्थासु वतो अद्रिवः ऋताधिजर्मिते धियम् मनोगिजम् इहत्यादधवाद्यायुजानः सोमभीतये हरि इन्द्रप्रदद्वसु अभिस्वरा अभिस्वरन्तु ये तव रुद्रासस्वक्षदश्रियम् उतो भरत्वदेर्विशो अभिप्रजाः इमा अस्य प्रदोत्तयः पदम् जोषन्त यद्दिवि। नाभा यज्ञस्य सन्दधुर्यथा विदे। अयम् दीर्घायचक्रभे प्रातिप्रयत्यध्वरे मिमीते यजमानुषद्विचक्ष वृषाजलिन्द्रते रसगुतो ते वृषणाहरी वृषा त्वम् सदक्रतो वृषाहवाः वृषाग्राभा वृषामधो वृषा सोमो अयम् सुतः वृषा यज्ञोजमिन्द्रधिवृषाहवाः वृषा त्वा वृषणम् हुवे वज्रम् चित्राभिरुचिभिः भावम् प्रतिष्ठुतिम् वृषाहवाः। यदिन्द्राहं यथा त्वमीशीयवस्वये स्तोतामे घोषकास्यात् शिक्षेयमस्मिन् सजीपते मनीषिणे यदहं गोपतिस्याम् धेनुष्टा इन्द्रसूनृता यजमानाय सुन्वते रामस्वं विद्युषी दुहे तते भर्ता श्रीराधस इन्द्रदेवो नमत्याः यद्वित्सस्तुतो मघम् यज्ञ इन्द्रमवर्धयद्यद्भूमिं व्यवर्धयत् चक्राणवोपशं दिवि वावृधानस्य ते स्वाधनानि जिज्ञुषाः भूतिन्दरिक्षमतिरन्मते सोमस्य रोचना इन्द्रो यदभिनद्बलम् उद्गाजदङ्गीरोभ्याविष्कृण्वन् गुहासतीः अर्वाञ्चम् नुनुते बलम् इन्द्रेण रोचना दिवो दृढानि दृंहितानि च स्थिराणि न परानुदे अपामोर्निर्मदन्निभस्तोम इन्द्रादिराजते विधे मदाः अराजिषुः त्वम् विश्वोपवर्धन इन्द्रास्युक्थवर्धनः सोदृणामुत भद्रकृत् इन्द्रमित्येषिनाहरी सोपपेयाय वक्षतः उपयज्ञम् सुराधसम् अपाम् फेनेन नमुचे शिर इन्द्रोदवर्ध्वजः विश्वायदजयस्पृधाः मायाभिरुत्सदृत्सदरिन्द्रद्यामानुरुक्षतः अवदस्योऽमृदोमुखाः असुन्वामिन्द्रसंसदम् विषूचीम् जनासजः सोमपावुत्तरो भवन् तम् अभिप्रकायतपुरुहूतम् पुरुष्टुतम् इन्द्रम् गीर्भिस्तविषमाविवासत यस्य द्विबर्हसो बृहत्सहो दाधाररोदसी गिरीङ्ग्रज्राम् अपस्वरवृषत्वना सराजसि पुरुष्टुताम् एको वृत्राणि जिघ्नसे इन्द्रजैत्राश्रवस्याः जयन्तवे तम् ते मदम् गृणीमसि वृषणम् वृत्सुसा सहिम् लोककृत्नुमद्रिवो हरिश्रियम् येन ज्योतीम् शायवे मनवे च विवेदिथ मन्दानो अस्य बर्हिषो विराजसि तदद्या चित्तबुद्धिनोऽनुष्टुवन्ति पूर्वथा वृषपत्नीरपोजया दिवे दिवे तपत्यदिन्द्रियम् बृहत्तपसुष्णमुदक्रतुम् वज्रम् दिशादिधिषणापरेण्यम् तवद्योरिन्द्रपौंस्यम् पृथिवी वर्धति श्रवाः त्वामापः पर्वतासश्च हिन्विरे त्वाम् विष्णुर्बृहन् क्षयो मित्रो गृह्णाति वरुणः त्वाम् सद्भो मदत्यनुमारुतम् त्वम् वृषादनानाम् मङ्गिष्ठ इन्द्रजिज्ञिषे तत्रा विश्वास्वपत्यानि दधिषे तत्रा त्वम् पुरुष्टुताम् एको वृत्राणि तोषसे नान्य इन्द्रात्करणम् भूय इन्वति यदिन्द्रमन्मदस्त्वानाहमन्तभूतये। अस्माकेभिर्भिरत्रा हरम् क्षयाय नो महे विश्वारूपाण्याभिषम् इन्द्रम् चैत्राय हर्षया सतीपतिम्।